ॐ श्रीगणेशाय नमः। सालग्रामस्तोत्रम्। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकम् वैदेही मुखपद्मलुब्धमधुपं पौलस्तसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरम् शत्रुघ्नेन हनुमता च भरते नासेवितं राघवम् जयति जनकपुत्री लोकभर्त्री नितान्तम् जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति सुभगराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मजाता ह्ययोध्या। श्री गणेशाय नमः। अस्य श्री सालग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्री सालग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमम्। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णां महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारि पापहारे नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षालयं शुद्धं ततोऽयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यग्फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तं तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नान्ति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यम्
खण्डिताः स्फुटिताः भिन्ना वह्नि दग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः शुकरः वामे दरिद्रवर्णस्तु दृश्यते वराहरूपिणं देवं कुर्माङ्गैरपि चिह्निताम् गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहम् नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम् शङ्खचक्रगदा कुर्मां शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणम् दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णं पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवलक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्ने चक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारणेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूज्य ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रम् यः पठेद्विजोत्तमः स गच्छेत् परमस्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुर्लोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णो पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यस्य चैधास्य कृष्ण प्रतिभवमपराधुर्मुग्धसायुज्य दोभूर्
वद किमुपदमागस्तस्य तेस्ते क्षमाया मह्यं मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनो ग्रह एष एव तदभृत्य परिचारकभृत्य भृत्यस्य भृत्य इति मां स्मरलोकनाथम् इति श्री भविष्योत्तरपुराणे श्रीकृष्णयुधिष्ठिरसंवादे शालग्रामस्तोत्रं सम्पूर्णम्। ॐ श्रीगणेशाय नमः। विष्णोर्दिव्यसहस्रनामस्तोत्रम् श्रीवेदव्यास उवाच। ॐ अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीनारायणो देवता अमृतासूद्भवो भानुरिति बीजम् देवकी नन्दनः तिष्ठेति शक्तिः उद्भवः क्षोभणो देवः इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रे कीलकम् सारङ्ग धन्वा गदाधरा इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसाम सामगः सामेति कवचम् आनन्द परं ब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनम् श्री विश्वरूप इति ध्यानम् श्री महाविष्णुर्प्रीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ॐ श्री परमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्तः कमर्चन्तः प्राप्नुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन्नित्यं भक्त्याः पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तुवेच्चे नरः सदा परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानाभ्यो यया पिता यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये
ऋषिर्नाम सहस्रांश वेदभ्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकी सुतः अमृतासोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्त्यर्थे विनियोजयेत् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यन्तं नमामि पुरुषोत्तमम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभुवत् प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वाशिवस्ताणुर्भूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनस्तष्टा स्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रबोधस्त्रेककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी वेधामी विक्रमाक्रमः अनुत्तमो धुराधर्षा कृतज्ञा कृतिरात्मवान् सुरेशः शरणं शर्मः विश्वरेता प्रजाभवः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धिः सर्वादिरच्युतः वृषा कपिमेयात्मा सर्वयोगविधिश्रिता वसुर्वसुमना सत्या समात्मा समिता समः अमोघा पुण्डरीकाक्षो वृषकर्मः वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृता शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गदधाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वेद्य सदा योगे वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यपु श्रीमान् मे आत्मा महाधृत् महेशवासो महीभरता श्रीनिवासो सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यु सर्वदिक्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्यपराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधे अग्रणीर्ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रवान् आवर्तनो निवृतात्मा संवृत संप्रतर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग् विश्वविग्विभो सत्कर्ता सत्कृता साधुर्जैनुर्नारायणो नरः असंख्येयो प्रमेयात्मा श्रेष्ठा श्रेष्ठ गच्छुते सिद्धार्था सिद्ध संकल्पा सिद्धिदा सिद्ध साधनः वृषाहि वृषपो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा सपिविष्टा प्रकाशनः ओजस्तेजो धुतिधरा प्रकाशात्मा प्रतापनः ऋद्धा स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युते अमृतासोद्भवो भानो ससबिन्धु सुरेश्वरः औषधं जगतः सहितो सत्यधर्मा पराक्रमः
भूतमभ्यवत्नाता पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृतयुगावर्तो नैकरूपो महत्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तयेत् इष्टो विशिष्टा श्रेष्ठेष्टा सकण्डे नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रत्युतः प्राणः प्राणदो वासभानुजः अपां निधिरधिष्ठानमप्रमन्ता प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारासुरासुरिजनेश्वरः अनुकूला सता वर्ता पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्द्राक्ष पद्मगर्भः शरीरभृत् महर्षवृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलो सम्भवो भीमा संयज्ञो हविर्हरे सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् वितासनः उद्भवो चोभनो देवाश्रे गर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थाना सस्तानस्तानदो ध्रुवः परर्धे परम स्पष्टस्तुष्टा पुष्टा शुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो नयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषः प्राणः प्राणदो प्रणवः पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणो प्रमाणं बीजमव्ययम् अर्थो नरतो महाकोशो महाभोगो महाधनः अनिर्वर्णस्तविष्टो भूर्धर्यूपो महामकः नक्षत्र नेमि नक्षत्रे क्षमा क्षमा समेहनः यज्ञज्यो महेजश्च कृतो सत्रासतां गतिः सर्वदर्शे विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोषा सुगता सुहृत् मनोहरो जितक्रोधो वीरबाहुरुदारुणः स्वापदा सवसो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मभुग्धर्मकिद्धर्मी सदमक्षरमक्षरम् अभिज्ञाता सहस्रासुरविधाता कृतलक्षणः गभस्तनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिर्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरबोधभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमा पुरुषितपुरुषोत्तमः विनयो जया सत्यसन्ध्यो दसारा सात्वतां पते जीवो विनेतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाराज स्वाभाव्योजिता मित्रः परमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः त्रिपदश्रितसाध्यक्षो महाशृङ्गः कृतान्तकृत् महाबराहो गोविन्दासुसेणः कनकाङ्गदेः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यासाङ्गोजितः कृष्णो दृढासङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दे वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुरदारुणो द्रविडप्रदः दुष्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषग् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गा शान्तिदा त्वष्टा कुवदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रीसा श्रीनिवासा श्रीनिधे श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोक्यत्रयाश्रयः स्वक्षा स्वक्षदानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदेन सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरता प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरासूरा सौर्यदेश्वरः
त्रिलोकात्मा त्रिलोकेशा केशवः केशिहा हरिः कामदेवः कामपाला कामी कान्ता कृतागमः अनिर्देश्यो पुरुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकिद् ब्रह्म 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 विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मणे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तवः प्रियः स्तोत्रम् स्तुते स्तोत्रामृण प्रियः पूर्णा पूर्णयितां पुण्या पूर्णकीर्तिरधामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गते सत्कृते सत्ता सद्भूते सत्परायणम् सूरसेनो युधश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्ते सताननः एको नैकासवः किमि यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमाशून्यो धृताशीलश्चलाचलः हमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेजदो धन्या सत्यमेधा धराधरः तेजो वृक्षो द्युतिधरः सर्वशास्त्रवृताम्बरः पग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदग्विदेकपात् समावर्तो निवृत्तात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभासुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वबीजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महाहर्दो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दरः कुन्दा पर्जन्यो पावनो निलः अमृता सोमृतोपो सर्वज्ञा सर्वतोमुखः सुलभा सुवृता चिद्दा शत्रुदे शत्रुतापनः न्यग्रोधो दुन्दरो स्वत्तश्चाणुरान्धर्यशोधनः सहस्रार्थे सप्तजीवा सप्ताधौ सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृत् भयनाशनः आणुर्बृहत्कृत स्थूलो गुणवृन्निर्गुणो महान् अधृता स्वधृता स्वाक्षा प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सा सर्वकामदः आश्रमाश्रमणः क्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतवेग्विभो रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोग्धा सुखदो नैग्रजोग्रजः अनिर्वर्णा सदामर्षै लोकाधिष्ठानमद्भुतः सनात सनातनतमः कपिरः कपिरव्ययः स्वस्तितः स्वस्तिकृत् स्वस्ते स्वस्ति भोक् स्वस्ति दक्षिणः हराद्रा कुण्डली चक्रे मिक्रवर्जुत्सासनः शब्दातिका शब्दसः शिशिरः सर्वरीकरः अक्रोरापे सलो दक्षो दक्षिणः दक्षिणाम्बरः विद्वत्तमो भीतभयः पुण्यः सर्वणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तशिरजितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मनादिभिर्भीमो भीम पराक्रमः आधार निलयो दाता पुष्पः सह प्रजागरः ऊर्ध्वङ्गः सदपदाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवत्सातरस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृति यज्ञकृति यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृति यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैकानः श्यामगायनः देवके नन्दनः तष्टाचिते सा पापनाशनः शङ्खबृन्नन्दके चक्रे सारङ्गधनुवा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ
श्रीगणेशाय नमः। सालग्रामस्तोत्रम्। श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्तसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवम्। जयति जनकपुत्री लोकभर्त्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः। जयति सुभगराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मजाता ह्ययोध्या। श्री गणेशाय नमः। अस्य श्री सालग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्री सालग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमम्। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णां महाक्षेत्रवसुन्धरा। सालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। सालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारे नमोऽस्तुते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षालयं शुद्धं ततोऽयं ब्रह्महत्यां व्यपोहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यग्फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तं तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः। यो स्नान्ति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिताः स्फुटिताः भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं चैव
न तीर्थं न च भावना न स्तुतिर्नोपचारश्च सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः शुकरः वामे दरिद्रवर्णस्तु दृश्यते वराहरूपिणं देवं कुर्माङ्गैरपि चिह्निताम् गोपदं तत्र दृश्येत वाराहं वामदं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहम् नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम् शङ्खचक्रगदा कुर्मां शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणम् दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णं पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवलक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग् वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्ने चक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारणेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूज्य ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रम् यः पठेद्विजोत्तमः स गच्छेत् परमस्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुर्लोकं स गच्छति दशावतारो देवानां पृथग् वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यस्य चैधास्य कृष्ण प्रतिभवमपराधुर्मुग्धसायुज्य दोभूर्वद किमुपदमागस्तस्य तेस्ते क्षमाया मह्यं मनः फलमिदं मधुकैटभारे
मत्प्रार्थनीयमदनो ग्रह एष एव तदभृत्य परिचारकभृत्य भृत्यस्य भृत्य इति माम् स्मरलोकनाथम् इति श्री भविष्योत्तरपुराणे श्रीकृष्ण युधिष्ठिर संवादे शालग्रामस्तोत्रम् सम्पूर्णम्। ॐ श्रीगणेशाय नमः। विष्णोर्दिव्यसहस्रनामस्तोत्रम् श्रीवेदव्यास उवाच। ॐ अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीनारायणो देवता अमृतासूद्भवो भानुरिति बीजम् देवकी नन्दनः तिष्ठेति शक्तिः उद्भवः शोभनो देवः इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रे कीलकम् सारङ्गधन्वा गदाधरः इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामगः सामेति कवचम् आनन्द परम् ब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनम् श्री विश्वरूप इति ध्यानम् श्री महाविष्णुर्पीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ॐ श्री परमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायन उवाच। श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्तः कमर्चन्तः प्राप्नुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन् नित्यं भक्त्याः पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तुवेच्चे नरः सदा परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानाभ्यो यया पिता यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रांश वेदभ्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः अमृतासूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोजयेत्
विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभुवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसी वपु श्रीमान् केशवः पुरुषोत्तमः सर्वासिभस्ताणुर्भूतादिनिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभो विश्वकर्मा मुनस्तष्टास्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रबोधस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी वेधामी विक्रमाक्रमः अनुत्तमो धुराधर्षा कृतज्ञा कृतिरात्मवान् सुरेशः शरणं शर्मः विश्वरेता प्रजाभवः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धिः सर्वादिरच्युतः वृषा कपिमेयात्मा सर्वयोगविधिश्रिता वसुर्वसुमना सत्या समात्मा समिता समः अमोघा पुण्डरीकाक्ष वृषकर्मः वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृता शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गदधादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघा सुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदो वेद्य सदा योगे वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य श्रीमान् मे आत्मा महाधृत् महेश वासो मही भरता श्रीनिवास सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दां पते मरेचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभा सुतपा पद्मनाभा प्रजापतिः अमृत्यु सर्वदिक्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्यपराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधे अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रवान् आवर्तनो निवृतात्मा संवृत संप्रतर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग् विश्वविग्विभो सत्कर्ता सत्कृता साधुर्जैनुर्नारायणो नरः असंख्येयो प्रमेयात्मा श्रेष्ठा श्रेष्ठ गच्छुते सिद्धार्था सिद्ध संकल्पा सिद्धिदा सिद्ध साधनः वृषाहि वृषपो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा सपिविष्टा प्रकाशनः ओजस्तेजो धुतिधरा प्रकाशात्मा प्रतापनः रिद्धा स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युते अमृतासोद्भवो भानो ससबिन्धु सुरेश्वरः औषधं जगतः सहितो सत्यधर्मा पराक्रमः भूतभव्यवत्नाथा पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृतयुगावर्तो नैकरूपो महात्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टा विशिष्टा श्रेष्ठेष्टा स्कन्धे नहुसो वृषः
क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रत्युतः प्राणा प्राणदो वासभानुजः अपां निधिरधिष्ठानमप्रमन्ता प्रतिष्ठितः स्कन्धा स्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारासुरासुरिजनेश्वरः अनुकूला सता वर्ता पद्मी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भः शरीरभृत् महर्षवृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलो सम्भवो भीमा संयज्ञो हविरहरे सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् वितासनः उद्भवो चोपणो देवाश्रे गर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानासस्तानस्तानदो ध्रुवः परर्धे परम स्पष्टस्तुष्टा पुष्टा शुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो नयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषः प्राण प्राणदो प्रणवः पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः काला परमेष्टि परिग्रहः उग्रः संवत्सलो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणो प्रमाणं बीजमव्ययम् अर्थो नरतो महाकोशो महाभोगो महाधनः अनिर्वर्णस्तविष्टो भूर्धर्यूपो महामकः नक्षत्रनेमि नक्षत्रे क्षमा क्षमा समेहनः यज्ञज्ञो महेजश्च कृतो सत्रासतां गतिः सर्वदर्शे विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोषा सुगता सुहृत् मनोहरो जितक्रोधो वीरबाहुरुदारुणः स्वापदा सवसो व्यापैनाकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मभुग्धर्मकिद्धर्मी सदमक्षरमक्षरम् अविज्ञाता सहस्रासुरविधाता कृतलक्षणः गवस्तनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिर्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरबोधभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमा पुरुजित पुरुषोत्तमः विनयो जया सत्यसन्ध्यो दसारा सात्वतां पते जीवो विनेतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाराज स्वाभाव्योजिता मित्र परमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मात्र विक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्गा कृतान्तकृत् महाबराहो गोविन्दासुषेणः कनकाङ्गदेः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यासाङ्गोजितः कृष्णो दृढा सङ्कर्षणोच्युतः वर्णो वारुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दे वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुरतारुणो द्रविडप्रदः दुष्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषग् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गा शान्तिदा त्वष्टा कुवदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रीसा श्रीनिवासा श्रीनिधे श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोक्यत्रयाश्रयः स्वक्षा स्वक्षदानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदेना सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरता प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरासूरा सौर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवः केशिहा हरिः कामदेवः कामपाला कामी कान्ता कृतागमः
अनिर्देश्यो पुरुर्विष्णुर्वीरोदन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकिद् ब्रह्म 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 विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तवा प्रियः स्तोत्रम् स्तुते स्तोत्रामृण प्रियः पूर्णा पूर्णयितां पुण्या पूर्णकीर्तिरधामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवे सद्गते सत्कृते सत्ता सद्भूते सत्परायणम् सूरसेनो युधश्रेष्ठा सन्निवासो सुयामुनः भूता वासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्ते सताननः एको नैका सवः किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमाशून्यो धृताशीलश्चलाचलः हमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेजदो धन्या सत्यमेधाधराधरः तेजो वृक्षो द्युतिधरः सर्वशास्त्रवृताम्बरः पग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदग्विदेकपात् समावर्तो निवृतात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभासुलोचनः अर्को वाजसना शृङ्गी जयन्ता सर्वबीजये सुवर्णबिन्दुरक्षोभ्य सर्ववागेश्वरेश्वरः महाहर्दो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दरः कुन्दा पर्जन्यो पावनो निलः अमृतासोऽमृतोपो सर्वज्ञ सर्वतोमुखः सुलभा सुवृता चिद्दा चतुर्दे चतुर्तापनः न्यग्रोधो दुन्दरो स्वत्तश्चाणुरान्धन्यशोधनः सहस्रार्थे सप्तजीवा सप्ताधौ सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः आणुर्बृहत्कृत स्थूलो गुणवृन्निर्गुणो महान् अधृता स्वधृता स्वाक्षा प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमाश्रमणः क्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुत विभो रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुत भुग्भोग्धा सुखदो नैग्रजोग्रजः अनिर्वर्णा सदामर्षै लोकाधिष्ठानमद्भुतः सनातन तमः कपिरः कपिरव्ययः स्वस्तिदा स्वस्तिकृ स्वस्ते स्वस्ति भुक् स्वस्ति दक्षिणः हराद्रा कुण्डली चक्रे मिक्रवर्जुत्सासनः शब्दातिका शब्दसः शिशिरः सर्वरीकरः अक्रूरापेसलो दक्षो दक्षिणः दक्षिणाम्बरः विद्वत्तमो भीतभयः पुण्यः सर्वणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तशिरजितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मनादिभिर्भीमो भीम पराक्रमः आधारनिलयो दाता पुष्पः सः प्रजागरः ऊर्ध्वङ्गः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवत्सातरस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृति यज्ञकृति यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृति यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैकानः श्यामगायनः देवके नन्दनः तष्टाचिते सा पापनाशनः शङ्खबृन्नन्दके चक्रे सारङ्गधनुवा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः। ॐ श्रीगणेशाय नमः। शालग्रामस्तोत्रम्
श्रीरामं सह लक्ष्मणं सकरुणं सीतान्वितं सात्विकं वैदेही मुखपद्मलुब्धमधुपं पौलस्तसंहारिणं वन्दे वन्द्यपदाम्बुजं सुरवरं भक्तानुकम्पाकरं शत्रुघ्नेन हनुमता च भरते नासेवितं राघवम् जयति जनकपुत्री लोकभर्त्री नितान्तं जयति जयति रामः पुण्यपुञ्जस्वरूपः जयति सुभगराशिर्लक्ष्मणो ज्ञानरूपो जयति किल मनोज्ञा ब्रह्मजाता ह्ययोध्या श्री गणेशाय नमः। अस्य श्री शालग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालग्रामस्तोत्रमन्त्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमम्। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णां महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारे नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालयं शुद्धं ततोऽयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यग्फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तं तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नान्ति नित्यं पुरुतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिताः स्फुटिताः भिन्ना वह्नि दग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं चैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवम्
शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः शुकरः वामे दरिद्रवर्णस्तु दृश्यते वराहरूपिणं देवं कुर्माङ्गैरपि चिह्निताम् गोपदं तत्र दृश्येत वाराहं वामदं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहम् नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम् शङ्खचक्रगदा कुर्मां शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणम् दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णं पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवलक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्ने चक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारणेत् सदा विष्णो दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूज्य ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेद्विजोत्तमः स गच्छेत् परमस्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुर्लोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुर्नैवेद्यभक्षणात् विष्णो पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यस्य चैधस्य कृष्ण प्रतिभवमपराधुर्मुग्धसायुज्य दोभूर्वद किमुपदमागस्तस्य तेस्ते क्षमाया मह्यं मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनो ग्रह एष एव
तदभृत्य परिचारकभृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथम्। इति श्री भविष्योत्तरपुराणे श्रीकृष्ण युधिष्ठिर संवादे सालग्राम स्तोत्रम् सम्पूर्णम्।